रूपकालङ्कारे चन्द्रज्योत्स्ना इत्यादि श्लोकः समाप्तः। विशदपुलिने सैकतेऽस्मिन् सरैवाः वादद्यूतं चिरतरवहो सिद्धयूनो कयोश्चित् एकोक्तिप्रदवनिहतं कैटभं कंसमन्यः सत्वं तत्त्वं कथय भगवन् को हतस्तत्र पूर्वं पूर्वं कः मारितः अस्ति इति भगवन् हे देव भवानेव वदतु इति सिद्धयुवकौ उक्तवन्तौ। अत्र सत्वम् इत्यनेन यः कंस कैटभयोः हन्ता गरुडध्वजः तत्तादात्म्यं वर्णनीयस्य राज्ञः प्रतिपाद्य तं प्रति कंस कैटभवदयोः पौर्वापौर्यप्रश्नव्याजेन तत्तादात्म्यदृढीकरणात् पूर्वावस्थातः उत्कर्षापकर्षयोरविभावनात् च अनुभयाभेदरूपकम्। तथैव आर्डर् तथैव अस्ति क्रमः। अत्र सत्वम् इत्यस्ति खलु अन्तिमपादे सत्वं तत्त्वं कथय भगवन्। सत्वम् इत्यनेन सः त्वं सः विष्णुः त्वं मुखं चन्द्र इत्यादिवदेव तद्भवति। सः विष्णुः त्वं त्वम् इत्यनेन यः कंसकैटभयोः हन्ता कंसस्य कैटभस्य च हन्ता नाशयिता यः गरुडध्वजः गरुडध्वजो नाम नारायणः तत्तादात्म्यं तस्य अभेदः तादात्म्यं नाम अभेदः विष्णुतादात्म्यं गरुडध्वजः तस्य तादात्म्यं वर्णनीयस्य राज्ञः प्रतिपादितं जातं। वर्णनीयः राजायः अस्ति तस्य तथा कृतं विष्णुतादात्म्यं प्रतिपादितं जातं सत्वम् इत्यनेन। तं प्रति कंसकैटभवदयोः पौर्वापौर्यप्रश्नव्याजेन तत्तादात्म्यदृढीकरणात् सत्वं सः त्वं तत्त्वं कथय वस्तुस्थितिं वदतु। तत्र कः पूर्वं हतः इति प्रश्नः करोति। हतः पूर्वं कः अस्ति इति प्रश्नः। तं प्रश्नं कृत्वा एव अयं विष्णुः इति दृढीकरोति। तथैव जातं खलु प्रश्नस्य सम्यक् उत्तरं प्राप्तुं विष्णुमेव पृच्छन्नस्ति इति स्पष्टतया भाति। भगवन् इत्यपि शब्दप्रयोगः अस्ति। पौर्वापौर्यप्रश्नव्याजेन तत्र पूर्वम् एषः मृतो वा सः मृतो वा सः मृतो वा इति प्रश्नव्याजेन किं कृतवान् विष्णुतादात्म्यदृढीकरणं कृतवान्। प्रश्नः न क्रियते चेत् भवति किन्तु तथा दृढं न भवति। प्रश्नः कृतः इति कारणात् सम्यक् दार्ढ्यं तत्र उत्पन्नं। सिद्धयोनोः वादद्यूतम् अभवत्। तद्दृष्ट्वा अन्यः नृपतिं पृच्छति सः त्वं सः विष्णुः त्वं कैटभस्यापि हन्ता कंसस्यापि हन्ता तादृशः त्वं तत्त्वं यथार्थं कथय। तत्र पूर्वं कः निहतः अस्ति कथय इति प्रश्नेन तत्तादात्म्यदृढीकरणात् विष्णुतादात्म्यदृढीकरणम् एव जातम् इति कारणात्
पूर्वावस्थातः नाम विष्णुरूपेण शुद्ध विष्णुरूपेण कश्चन अस्ति, स एव सम्प्रति नृपरूपेण वर्ण्यमानः अस्ति। तस्मात् शुद्धरूपी विष्णुः यः अस्ति तदवस्थातः अत्र राजावस्थायाम् उत्कर्षापकर्षयोः अविभावनात्, उत्कर्षस्य अपकर्षस्य वा अविभावनात् अदर्शनात् न दृश्यते न ज्ञायते इति कारणात् सत्यं विष्णु अवस्थायां राजावस्थायां च उत्कर्षापकर्षभावः श्लोकतस्तु न गम्यते। तो हि सिद्धयोनोः कलहः तत्रैव, कैटभः पूर्वं मृतो वा कंसः पूर्वं मृतो वा। अन्यमन्यं पृच्छामश्चेत् भिन्नभिन्नतया कथयन्ति। कंसः इति केचित्, कैटभः इति केचित्, न ज्ञायते इति केचित्। तर्हि कुत्र पृच्छामः चेत् विष्णुमेव पृच्छामश्चेत् वस्तुस्थितिः ज्ञायते। मीडियेटर् भवति चेत् क्लेशः। तस्मात् सः त्वं कथय इत्युक्तं, स एव विष्णुः साक्षात् अत्र गृहीतः इति कारणात् मूलविष्णुतः अत्र न्यूनत्वं वा उत्कर्षो वा न प्रतीयते। तस्मात् अनुभयाभेदरूपकम् अस्मिन् श्लोके अग्रिमश्लोके वेदाद्वेधा ब्रह्मं चक्रे कान्तासु कनकेषु च तासु तेष्वप्यनासक्तः साक्षात् भर्गो नराकृतिः। वेदाः नाम ब्रह्मा द्वेधा ब्रह्मं चक्रे, द्विधा भ्रमं कृतवान्। वेदाः नाम सृष्टिकर्ता ब्रह्मा, अयं द्विधा भ्रान्तिं सृष्टवान्। कान्तासु कनकेषु च, कान्ता विषये पुनः सुवर्णस्य विषये भ्रमं सृष्टवान् अस्ति जगति। तस्मात् तत्र कनकं नाम केवलं सुवर्णमित्येव न अर्थः, सम्पत् इत्यस्मिन् अर्थे धनं सम्पत् इत्यर्थः स्वीकरणीयः। कान्ता विषये अर्थात् महिलानां विषये पुनः सम्पदः विषये भ्रमं सृष्टवान् अस्ति। तासु तेष्वप्यनासक्तः साक्षात् भर्गो नराकृतिः। तासु नाम महिलासु कान्तासु अनासक्तः, तेषु नाम कनकेषु धनेषु अनासक्तः, तासु तेष्वपि अनासक्तः साक्षात् भर्गः, साक्षात् शिव एव। भर्गशब्दस्य अर्थः शिवः। भर्गः भर्गो भर्गा इति अन्यत् भर्गस् इति शब्दः सः न। भर्गो देवस्य धीमहि भर्गस् शब्दः। अत्र भर्गः भर्गौ भर्गः, भर्गः शिवः, साक्षात् भर्गः अयं नराकृति, मानव आकारं प्राप्तवान् भर्गः शिवः। यः कोऽपि मानवः शिवः न भवति यः तासु तेषु नाम कान्तासु कनकेषु धनेषु अत्यन्तमनासक्तः अस्ति, सः नराकृतिः भर्गः। मानवाकारवान् शिवः, शिव एव भवति, शिवः अपि तथैव अर्धनारीश्वररूपेण प्रसिद्धः अस्ति। देहस्य अर्धभागे कान्ता एटर्नली अटैच्ड अस्ति शिवस्य, अथापि
योगीश्वरः इत्युच्यते। तपोमग्नः भवति सर्वदा। इन्द्रियनिग्रहः आवश्यकः चेत् शिवः प्रार्थनीयः इत्यस्ति। माध्वसम्प्रदायेऽपि अस्ति एतत्। शिवः प्रार्थनीयः इन्द्रियनिग्रहार्थं। योगीश्वरः, योगेश्वरः कृष्णः, योगीश्वरः शिवः। पुनः शिवः ईश्वरः इत्युच्यते। ईश्वरशब्दस्य अर्थ एव ऐश्वर्यवान् भवति एव। अकिञ्चनः सन् प्रभवः स सम्पदां त्रिलोकनाथः पितृसंज्ञगोचरः स भीमरूपः शिव इत्युदीर्यते। कालिदासेन वर्णितमेतत्। अयं सम्पदां प्रभवः, सम्पदाम् उत्पत्तिस्थानं शिवः, किन्तु भिक्षुरूपं गृहीतवान्। सम्पदनासक्तः अस्ति, विरक्तः अस्ति, तपस्वी अस्ति, योगी अस्ति। कान्ता देहलग्ना एव अस्ति, किन्तु अयं काममेव दग्धवान्, कामं दग्धवान् शिवः। तस्मात् तासु तेषु अनासक्तः। अस्य अर्थः, श्लोकस्य अर्थः, सः कान्तां कदाचिदपि न इच्छेत्, न स्पृशेत्, धनं न इच्छेत्, न स्पृशेत् इति न भावः तथा। कान्तयापि व्यवहरति, धनेनापि व्यवहरति। तत्र अन्धतया अटैचमेंट भिन्न, अटैचमेंट भिन्न। अटैचमेंट सम्पादयन्ति केचन। सर्वं त्यक्तवन्तः दृश्यन्ते, किन्तु सर्वं मनसि तिष्ठति। कर्मेन्द्रियाणि संयम्य आस्ते मनसा स्मरन् इन्द्रियार्थान् मूढात्मा मिथ्याचारस्य उच्यते। कर्तव्यं न इति न, कथं कर्तव्यम् इत्यत्रैव अस्ति। धनमपि तथैव मोहकरं भवति, बहु मोहकरं। तत्रापि अनासक्तः भवेत्। अनासक्तः नाम धनमोहितः न भवेत् इत्यर्थः। तासु तेषु अपि अनासक्तः साक्षात् भर्गो नराकृति। अत्र साक्षादिति विशेषणेन विरक्तस्य प्रसिद्धशिवतादात्म्यम् उपदर्श्य नराकृतिरिति दिव्यमूर्तिवैकल्यप्रतिपादनात् न्यूनाभेदरूपकं सत्यम्। अत्र ईदृशः जनः साक्षात् भर्गः, ईदृशः अयं साक्षात् शिवः, मुखं चन्द्रः इत्यवदेव जातम्। अभेदरूपकमस्ति, किन्तु नराकृतिः, अयं शिवः किन्तु नराकृतिः इति जातम्। अर्थात् दिव्यशिवः यः अस्ति तन्मूर्ते किञ्चित् वैकल्यं जातं, मर्त्यत्वम् आगतं, मानवत्वम् आगतं। शब्दे तथा अस्ति, नराकृतिः। तस्मात् वर्णनीय शिवावस्थायां प्रकृते मूलशिवतः किञ्चित् वैकल्यं दृश्यते, दिव्यत्वं प्रणष्टम्। अयं जनः साक्षात् शिव एव, किन्तु नराकृतिः, दिव्याकृतिः इति न वर्णितम्। तस्मात् वर्णनीये विषये किञ्चित् न्यूनत्वम् आगतम्। तस्मात् न्यूनाभेदरूपकम्।
साक्षात् विशेषणेन साक्षादिति विशेषणेन विरक्तस्य कस्यचित् विरक्तः कश्चन वैराग्यवान् कश्चन जनः तस्य प्रसिद्धशिवतादात्म्यम् उपदर्श्य प्रसिद्धः यः शिवः कैलासवासः पार्वतीभर्ता इत्यादि रूपेण प्रसिद्धः शिवः तत् शिवतादात्म्यं शिवाभेदम् उपदर्श्य दर्शयित्वा नराकृतिः इत्यनेन किं कृतवान् कविः दिव्यमूर्तिवैकल्यप्रतिपादनं दिव्यमूर्तिः यः अस्ति शिवः ततः किञ्चित् वैकल्यं न्यूनत्वं त्रुटिं प्रतिपादितवान् तत्कारणात् तथा प्रतिपादनात् न्यूनाभेदरूपकम् न्यूनत्वमागतम् त्वय्यागते किमिति वेपतयेष सिन्धुः त्वं सेतुमन्थकृततः किमसौ बिभेति द्वीपान्तरेऽपि न हि ते त्यवशं वदोद्य त्वां राजपुङ्गव निषेवत एव लक्ष्मी। प्रायः एषः श्लोकः अपैदीक्षितस्यैव श्लोकः स्यात्। त्वय्यागते किमिति वेपतयेष सिन्धुः त्वं सेतुमन्थकृततः किमसौ बिभेति द्वीपान्तरेऽपि न हि ते स्त्यवशं वदोद्य त्वां राजपुङ्गव निषेवत एव लक्ष्मी। कश्चन राजा अत्र वर्ण्यते दीक्षितस्य श्लोकः न स्यात् अग्रिम अध्याये अस्ति। कश्चन राजा अत्र वर्ण्यते हे राजपुङ्गव हे राजश्रेष्ठ त्वां लक्ष्मीः निषेवते एव लक्ष्मीः लक्ष्मी नाम विष्णोः पत्नी अस्ति खलु लक्ष्मीः लक्ष्मीः त्वां निषेवते एव सेवते एव सा त्वामेव आश्रित्य सर्वदा तिष्ठति इत्यर्थः निषेवते एवमस्ति किन्तु त्वयि आगते सति किमिति वेपतये एषः सिन्धुः एषः सिन्धुः नाम अत्र समुद्रः इत्यर्थः सिन्धुशब्दः पुल्लिङ्गे उच्यते चेत् समुद्रः इत्यर्थः स्त्रीलिङ्गेऽपि प्रयोगः अस्ति सिन्धुशब्दस्य सः शब्दः भिन्नः सः नदी इत्यस्मिन् अर्थे सिन्धु नदी सः भिन्नः स्त्रीलिङ्गशब्दः अयं सिन्धुशब्दः भिन्नः पुल्लिङ्गशब्दः एषः इति प्रयोगः अस्ति खलु एषः सिन्धुः त्वय्यागते किमिति वेपते भवान् यदा आगच्छति तदा एषः समुद्रः कस्मात् कारणात् कम्पते भवान् यदा आगच्छति तदा अयं समुद्रः कम्पते किमर्थं भोः एतत् राजन् इति राजानं प्रति एव कश्चन कथयन्नस्ति राजन् भवान् यदा अत्र आगच्छति समुद्रतीरम् आगच्छति तदा किं चिन्तयित्वा सः सिन्धुः वेपते कम्पते वेपते नाम कम्पते कविः उक्तवान् त्वं सेतुमन्थकृत् अतः बिभेति किमसौ त्वं भवान् सेतुमन्थकृत् सेतुं च मन्थं च कृतवान् रामावतारकाले भवान् किं कृतवान् सेतुं कृतवान् समुद्रे समुद्रमध्ये महत् ब्रिड्ज् कृतवान् पुनः ततः पूर्वं कृतयुगे किं कृतवान् समुद्रस्य मन्थनं कृतवान् सेतुश्च मन्थश्च सेतुमन्थौ सेतुमन्थौ करोति सेतुमन्थकृत्
भाष्यकृत इत्यादि शब्दप्रयोगः अस्ति। ग्रन्थकृत, ग्रन्थकर्ता। सेतुश्च मंथश्च सेतुमन्थौ, सेतुमन्थौ यः करोति सः सेतुमन्थकृत्। त्वं सेतुमन्थकृत्, अतः असौ बिभेति किम्? एतस्मात् कारणात् सः भयं प्राप्नोति किम्? पुनः किमपि करिष्यति इदानीं मम देहे? देहस्य अन्तः एवं मन्थनं क्रियते किं स्यात्? कृतयुगे तथा कृतवान् विष्णुः, पुनः त्रेतायुगे किं कृतवान्? ब्रिड्ज् निर्मितवान्, देहोपरि ब्रिड्ज् क्रियते, किन्तु आक्षेपः कर्तुं न शक्यते। विष्णुः ज्येष्ठः, समुद्रः कनिष्ठः, तस्मात् दुःखं सोढव्यं। दुःखं तु भवति, उपरितनाधिकारिणः किं कुर्वन्ति? करोतु इति, पुलिस् जनाः तथैव। इन्स्पेक्टर् यः भवति सः करोतु इति वदति, शुनकवत् तस्य ट्रीट्मेण्ट् करोति, सोढव्यमेव। तत्र रामः सेतुं कृतवान्, महाविष्णुः मन्थनं कृतवान्। तस्मात् समुद्रे यदा एषः आगच्छति तदा भयं, किमपि करिष्यति इदानीं। द्वीपान्तरेऽपि न हि तेऽस्त्यवशं वदोऽद्य, किन्तु अद्य किं जातमस्ति? द्वीपान्तरे अपि, अन्यस्मिन् द्वीपे अपि ते अवशं वदः तव अनदीनः, तव अनायत्तः, अनधीनः कोऽपि नास्ति। भारतद्वीपे तु सर्वं तव एव, तवाधिकार एव प्रवर्तते। अत्र अन्यत्र द्वीपे अपि, द्वीपशब्दः पूर्वकाले सम्प्रति अस्माभिः खण्डशब्देन उच्यते। एशिया, यूरोप्, आफ्रिका इत्यादि शब्देन उच्यते। तथा सप्तद्वीपा वसुन्धरा इति श्लोकवाक्यमस्ति। सप्तद्वीपात्मिका अस्ति वसुन्धरा। अंडमान इत्यादिकं न, अंडमान इत्यादिकमपि कियत् जाते, तावदेव जाते। भूमेः पूर्णकायः भवति सप्तद्वीपात्मकः, सप्तद्वीपाधिपतिः इत्युक्ते सप्तद्वीपाधिपतिः। अन्यस्मिन् द्वीपे अपि ते तव अवशं वदः, अवशं वदः नाम अनधीनः, वशं वदः नाम अधीन, अवशं वदः अनधीन, अनायत्तः। तादृशः कोऽपि द्वीपान्तरेऽपि नास्ति तव, सर्वे त्वदायत्ताः, त्वदधीनाः। त्वां लक्ष्मीः निषेवते एव, लक्ष्मीः त्वां पूर्णतया सेवते एव, त्वामेव आश्रित्य सर्वदा तिष्ठत्येव। राजपुङ्गव इति सम्बोधनम्। तर्हि किमुक्तं जातं? कश्चन जनः न सत्यं, कश्चन राजा कविना वर्ण्यते। हे राजन्, भवान् यदा समुद्रतीरं गच्छति तदा समुद्रः केनचित् कारणेन कम्पते। तदा मया शङ्का कृता, भवान् सेतुं कृतवान् पूर्वं, भवान् पूर्वं मन्थनं कृतवान्,
तस्मात् कारणात् एषः बिभेति वा इति अहं शङ्कितवान्। कविः वदति तथा। किन्तु विष्णुः मन्थनं यदा कृतवान् आसीत् तदा विष्णोः लक्ष्मी न प्राप्ता आसीत्। मन्थनात् परं लक्ष्मी प्राप्तिः जाता। तस्मात् लक्ष्मी प्राप्त्यर्थं तदा त्वया मन्थनं कृतम्। ततः परं रामः सेतुं कृतवान्। तदा रामावतारकाले लक्ष्मीरूपेण सीता आसीत्। न सीतारूपेण एव लक्ष्मी आसीत्। सा लक्ष्मीः श्रीलङ्काद्वीपे आसीत्। लङ्काद्वीपे। तस्मात् इदानीं किं जातं? त्वया प्राप्तव्यं किमपि आसीदिति कारणात् त्वया किं कृतं? मन्थनमपि कृतं, सेतुः अपि प्राप्तव्यम् आसीत्। लक्ष्मी प्राप्तव्या आसीत्। इदानीं पूर्णतया लक्ष्मीः त्वां सेवते। अनायत्तं तव किमपि नास्ति। एवं कविः वर्णितवान्। तर्हि किमुक्तं जातं तत्र? किमुक्तं जातं? राजानं कं कल्पयति कविः? विष्णु। विष्णुः इति कल्पयति। भवान् विष्णुः इति स्वीकृत्य वाक्यविन्यासः कृतः अस्ति अत्र। भवान् यदा आगच्छति तदा सः कम्पते। भवान् सेतुकृत् मन्थनकृत्, तस्मात् कारणात् तथा भीतिः इति प्रश्नः। भवान् सेतुकृत् मन्थनकृत् इत्यत्र नो डौट्, भवानस्तु कृतवान्, किन्तु तत्कारणात् भीतिः वा इति प्रश्नः। तत्कारणात् भीतिः मास्तु। किमर्थम्? अन्यस्मिन् द्वीपे प्राप्तव्यं किमपि नास्ति तव। रामावतारकाले अन्यस्मिन् द्वीपे सीतारूपेण स्थिता लक्ष्मी प्राप्तव्या आसीत्। रावणेन स्वीकृता आसीत्। तस्मात् सेतुः कृतः। कृतयुगे तु लक्ष्मी एव न प्राप्ता आसीत्। तस्मात् मन्थनं कृतम्। प्राप्तव्यं किमपि नास्ति। किमर्थं बिभेति भोः अयम्? तस्मादत्र राजा पूर्णतया विष्णुः इत्येव स्वीकृतः अस्ति। त्वं सेतुकृत् रूपकं तत्। त्वं विष्णुः। विवरणं किं कृतवान्? अत्र त्वं सेतुकृत् मन्थकृदिति सेतोरमृतमन्थनस्य च कर्ता पुरुषोत्तमेन सह वर्णनीयस्य तादात्म्यमुक्त्वा। तथापि त्वदागमनं सेतुबन्धनाय वा अमृतमन्थनाय वा इति समुद्रेण न भेतव्यम्। स्पष्टमस्ति, मया उक्तमेव अत्र। त्वं सेतु मन्थकृत् इति सेतोरमृतमन्थनस्य च कर्ता कर्त्रा पुरुषोत्तमेन सह। पुरुषोत्तमो नाम विष्णुः। पुरुषोत्तमः इत्युच्यते प्रसिद्धशब्दः अयम्। उत्तमः पुरुषत्वन्यः परमात्मेत्युदाहृतः न। यो मामेवम् असम्मूढः जानाति पुरुषोत्तमम्। अतोऽस्मि लोके वेदे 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 च प्रथितः पुरुषोत्तमः। भगवद्गीताग्रन्थे एवं वर्णितमस्ति। पुरुषोत्तमशब्दस्य प्रसिद्धिः विष्णुवित्। पुरुषोत्तमेन सह वर्णनीयः यः राजा अस्ति तस्य विष्णुना साकं तादात्म्यम् उक्त्वा विष्णुना साकम् अभेदं प्रतिपाद्य तथापि त्वदागमनं सेतुबन्धनाय वा अमृतमन्थनाय वा
इति समुद्रेण न भेतव्यम्। एवमस्ति चेदपि भवान् साक्षात् सेतुकृत् मंथकृत् अर्थात भवान् साक्षात् पुरुषोत्तम। एवमस्ति चेदपि समुद्रेण न भेतव्यम्, भयं न करणीयम् इत्यर्थः। सेतुबन्धनार्थम् आगच्छति वा पुनः इत्यादिकं कल्पयित्वा भयं न करणीयम्। द्वीपान्तराणाम् अपि त्वद्वशं वदत्वेन पूर्ववत् द्वीपान्तरे जेतव्याभावात्। अन्यद्वीपप्रदेशाः अपि त्वया आल्रेडी जिताः सन्ति इति कारणात् पुनः जेतव्यं, जेतुं योग्यमन्यत् नास्ति। जेतव्य अभावात्, जेतव्यं नाम जेतुं योग्यं, सम्प्रति तत् न जितं, जेतव्यमस्ति। जेतव्यान्तरम् अन्यत् जेतव्यं जेतव्यान्तरम् तदभावात् प्राप्तलक्ष्मीकत्वेन च, प्राप्तलक्ष्मीकत्वमस्ति विष्णोः प्राप्ता लक्ष्मी येन सह, प्राप्तलक्ष्मीकत्वेन च मंथनप्रसक्त्यभावाच्चेति। सीता प्राप्तिरपि नास्ति, पुनः लक्ष्मी अपि प्राप्ता अस्ति ऑलरेडी इति कारणात् मंथनप्रसक्तिरपि नास्ति इति पूर्वावस्थातः उत्कर्ष विभावनात् अधिकाभेदरूपकं सत्यम्। एवं तु भवति। प्रागवस्थायां विष्णोः लक्ष्मीप्राप्त्यर्थं मन्थनं करणीयम् आसीत्, एकं कार्यम् अवशिष्टमेव आसीत्। रामावतारकाले अपि सीता प्राप्तव्या इति कश्चन क्लेशः उत्पन्नः आसीत्, किन्तु इदानीं राजावस्थायां तव प्राप्तव्यं किमपि नास्ति, परिपूर्णः भवान् इति वर्णनेन राजरूपेण दृश्यमानस्य विष्णोः अत्र मूलविष्णुतः अपि उत्कर्षः। तस्मात् उत्कर्ष विभावनात्, उत्कर्षस्य अवगमात् दर्शनात् अधिकाभेदरूपकम्। पर्याप्तम् इति मन्ये। एतावदेव क्रियते प्रतिवर्षम्।